मूकं करोति वाचालं पंगुं लंघयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवं। सर्वेभ्यो नमो नमः। इदानीं दिनद्वयात् दिनत्रयात् अस्माभिः शाब्दबोधप्रक्रियामधिकृत्य प्रौढमनोरमा ग्रंथे तत्रापि कारकप्रकरणे किंचित पठ्यते पाठ्यते च। पुनरेकवारम् इदानीं ग्रंथपंक्तिमधिकृत्य अस्माभिः अग्रे उच्यते। भवद्भिः सर्वम् एतावत्पर्यन्तम् अवगतं प्राचां वैयाकरणानां नये व्यापारमुख्यविशेष्यकः शाब्दबोधः कर्तृप्रत्ययस्थले कर्मप्रत्ययस्थले च भवति। किंतु नव्यानां वैयाकरणानां मते क्रियामुख्यविशेष्यकः शाब्दबोधः तिङन्तस्थले अङ्गीक्रियते। कर्तृप्रत्ययस्थले व्यापारमुख्यविशेष्यकः शाब्दबोधः, कर्मप्रत्ययस्थले फलमुख्यविशेष्यकः शाब्दबोधः नव्यैः वैयाकरणैः अङ्गीक्रियते। किमर्थम् अङ्गीक्रियते तत्र कारणमपि दत्तम्। रूपकसूत्रे भाष्ये क्रियाप्रधानम् आख्यातम् इति भगवता निगदितं। पुनश्च हरस्वो नपुंसके प्रातिपदिकस्येति सूत्रेपि तथैव क्रियाप्रधानम् इत्युक्तं वर्तते। अतएव अस्माभिः वैयाकरणैः धात्वर्थमुख्यविशेष्यकः शाब्दबोधः तिङन्ते अङ्गीक्रियते। यद्यपि प्रकृतप्रत्ययार्थयोर्मध्ये प्रत्ययार्थस्य प्राधान्यम् औत्सर्गिकं भवति, किन्तु तिङन्तस्थले अस्य औत्सर्गिकस्य नियमस्य त्यागः भवति। पचति भवति पठति इत्यादिषु स्थलेषु वैयाकरणानां नये प्रत्यार्थापेक्षया प्रकृत्यर्थस्य धात्वर्थस्य प्राधान्यम् अङ्गीकृतं वर्तते। तस्मिन्नेव सन्दर्भे नैयायिकानामपि मतम् आगतं। तत्र उक्तं पाचकः व्रजति इत्यत्र यथा एकवाक्यता सर्वेषाम् अभिमता वर्तते, तथा एकवाक्यता पचति व्रजति इत्यत्र नैव अभिमता। पचति व्रजति इत्यनयोः एकवाक्यत्वं वैयाकरणमते खण्डितं भवति। अर्थात पचति व्रजति इत्यत्र एकं वाक्यं न भवति। पचतीति पृथग् वाक्यार्थः, व्रजति इत्यस्य पृथग् वाक्यार्थः इति मूले प्रोक्तमासीत्। कुतः अत्र किंचित चर्चा अस्माभिः विधेया। यथा गतदिने अस्माभिः प्रतिपादितं यत् एकवाक्यत्वं पचति व्रजति इत्यत्र नास्ति, यथा एकवाक्यत्वं पाचको व्रजति इत्यत्र भवति। नैयायिकानां मते स्यादेष दोषः। यथा पाचको व्रजति इत्यत्र एकवाक्यत्वं, तथैव पचति व्रजति इत्यत्रापि एकवाक्यत्वं स्यात्। तर्हि पूर्वमिदानीं विचारणीयं भवति। यथा मूले तु केवलं तावदेव लिखितं नैकं वाक्यं, तत्र उक्तं पाचको व्रजति इतिवत् पचति व्रजति इति नैकं वाक्यं, न एकं वाक्यम् इत्यस्य साधु इति शेषः अत्र कर्तव्यम् इति शब्दरत्नकारेण लिखितम्। अर्थात् पदसमूहः वाक्यम् इति वक्तुं शक्यते। यतो हि पचति इति एकं पदं, व्रजति इति एकं पदं, पदसमूहत्वम् अत्रापि अस्ति, किन्तु इदं वाक्यं साधु न भवति। कथं न भवति? वाक्यस्य यद् लक्षणं तेन लक्षणेन अनाक्रान्तमिदम्। अत्र वाक्यलक्षणं नैव प्रवर्तते इति कृत्वा पचति व्रजति इत्यस्य एकवाक्यत्वं नास्ति। वाक्यलक्षणं यद्यपि प्रसंगात् किंचित् अवश्यं वक्तव्यम्। अत्र बहवः विषयाः सन्ति। प्रायेण दिनद्वये सर्वेषां कृते लाभकरः भवति। यथा भवद्भिः
श्रुतमेव वर्तते वाक्यलक्षणं तत्रापि वाक्यलक्षणानि बहुविधानि समर्थः पदविधीति सूत्रे प्राप्यन्ते। कोशेऽपि एकं वाक्यलक्षणं दृष्टं वर्तते अमरसिंहेन प्रोक्तं वर्तते। अत्र उच्यते यत्र शब्दरत्नग्रन्थे लिखितं साधु इति शेषः अर्थात् पचति ब्रजति इत्यनयोः पदसमूहत्वेपि एकं वाक्यं न साधु। हेतुः तत्र प्रदत्तः भैरवीकारेण वाक्यलक्षणानाक्रान्तत्वात्। वाक्यलक्षणं यतः अत्र न प्रवर्तते इति कृत्वा अस्य वाक्यस्य साधुता नास्ति। तर्हि किं तावद् वाक्यलक्षणं यत् वाक्यलक्षणं पाचको ब्रजति इत्यत्र घटते, पचति ब्रजति इत्यत्र वाक्यलक्षणं न घटते। तत्र उक्तं भैरवीकृता यथा अमरसिंहेन लौकिकं वाक्यलक्षणं प्रोक्तं भवद्भिः सर्वैः ज्ञायते, तथापि अहं तस्य विवेचनं किञ्चित् करोमि। वाक्यलक्षणं तेन उक्तमस्ति सुपतिगन्तचयो वाक्यं क्रिया वा कारकान्विता। अत्र वा इति पदं चेदर्थे चेत् इत्यस्य अर्थे वा इति पदं प्रयुक्तं वाक्यलक्षणे वर्तते। सुपतिगन्तचयः अत्र लक्षणत्रयं निर्गतं भवति एकशेषद्वारा। अत्र समासः वर्तते सुपच तिगन्तञ्च इति सुपतिगन्ते। पूर्वम् इतरेतरयोगद्वन्द्वः, अनन्तरं सुपाविशिष्टं सुविशिष्टम् असुविशिष्टं तिगन्तम् इति सुपतिगन्तं। पुनः सुपतिगन्ते सुपतिगन्तञ्च इत्यनयोः एकशेषे सति सुपतिगन्तानि तेषां चयः वाक्यं। कदा वाक्यं? क्रिया वा चेत् क्रिया, यदि क्रिया कारकान्विता भवति। अत्र पश्यतु, अत्र सुबन्तानां चयः, तिगन्तानां चयः, पुनश्च सुबन्ततिगन्तचयः त्रयस्यापि वाक्यत्वम् अत्र लक्षणेन प्रतीयते। सुबन्तचयः इत्यस्य उदाहरणं वर्तते देवदत्तेन सयितव्यम्। अत्र यद्यपि अस्तीति क्रियापदस्य अध्याहारः कर्तुं शक्यते, किन्तु आवश्यकता नास्ति इति कृत्वा तिगन्तपदं विनैव सुबन्तद्वयपदघटितम् इदं वाक्यम्। अतः सुबन्तचयत्वम् अत्र घटते। तिगन्तचयः अत्यन्तं प्रसिद्धं पचति भवति इत्यत्रापि वाक्यलक्षणं घटते। पुनश्च तृतीयं भवति अत्यन्तं सार्वत्रिकं सुबन्ततिगन्तचयः। चैत्रः पचति, रामः गच्छति इत्यादीनि वाक्यानि। किन्तु केवलं पदसमूहमात्रेण वाक्यं न भवति, अपितु कारकान्विता क्रिया यदा भवति तदा एव एकवाक्यत्वम्। आहत्य इदानीं लक्षणं निर्गच्छति, लक्षणं भवति कारकान्वित क्रियाबोधकत्वे सति पदसमूहत्वं वाक्यत्वम् इति वाक्यलक्षणं समायाति। अत्र पश्यतु, पाचकः ब्रजति इत्यत्र यस्तावत् पाककर्ता तस्य पाककर्तुः ब्रजनक्रियायां संयोगानुकूलव्यापारे अन्वयः। अतः कारकान्विता या अत्र क्रिया ब्रजनक्रिया तद्बोधकत्वे सति पदसमूहत्वं वर्तते इति कृत्वा अत्र वाक्यलक्षणं घटते। किन्तु पचति ब्रजति इत्यत्र परस्परम् अन्वयः एव नास्ति वैयाकरणानां नये। कुतः? पचति इत्यस्य एककर्तृका पाकक्रिया इति बोधः, ब्रजति इत्यनेन एककर्तृका गमनक्रिया। अतः पाकक्रियायाः कर्तृत्वं गमनक्रियायां नास्ति।
अर्थात पाकक्रिया गमनं न करोति, अतः गमनक्रियायाः कर्तृत्वमिदानीं पाकक्रियायां वक्तुं न शक्यते। पुनश्च पाकक्रिया भिन्ना गमनक्रिया भिन्ना, अतः तयोः क्रिययोः अभेदः अपि वक्तुं न शक्यते। अतः कारकान्विता या क्रिया तादृशक्रियाबोधकत्वं पचति व्रजतीति समुदाये नास्तीति कृत्वा अत्र एकवाक्यत्वं न संघटते। अतएव लिखितं नैकं वाक्यं साधु। वैयाकरणानां मते अत्र एकवाक्यता न भवति। कुतः लौकिकं यद् वाक्यलक्षणं तल्लक्षणम् अत्र न घटते। किंच अन्यानि अपि वाक्यलक्षणानि तत्र तत्र दत्तानि सन्ति। यथा एकतिङ् वाक्यम् इदं लक्षणं तु न सार्वत्रिकम् अपितु तत्र व्याकरणशास्त्रोपयोगी इदं लक्षणं। तत्रापि समानवाक्ये इत्यस्य अधिकारे तत्र ये युष्मदस्मदादेशाः निघातादयः भवन्ति तद्विषयकम् इदं वाक्यलक्षणं। किन्तु अमरकोशे यद् वाक्यलक्षणं दत्तं तत् समानार्थकमपि वाक्यलक्षणं समर्थः पदविधीति सूत्रे प्राप्यते। तच्च भवति सविशेषणम् आख्यातं वाक्यम् इति वाक्यलक्षणम्। इदं यद् वर्तते तद् वाक्यलक्षणं तत्र अमरसिंहेन उक्तं यद् वाक्यलक्षणं तत् समानार्थकं भवति। पुनश्च तत्र मीमांसाशास्त्रे यद् वाक्यलक्षणं वर्तते तस्यापि अयमेव अभिप्रायः। यदा एकार्थविशेष्यक विशिष्टार्थबोधजनकत्वं पदसमूहे भवति तदा एव एकवाक्यत्वम्। यथा पचति व्रजति, यथा पाचकः व्रजति, अत्र सर्वापेक्षया एकः एव प्रधानं संयोगानुकूलव्यापारः। अतः तद्विशेष्यक विशिष्टार्थबोधजनकत्वं पाचको व्रजति इत्यत्र वर्तते इति कृत्वा अत्र एकवाक्यत्वं घटते। किन्तु पचति व्रजति इत्यत्र पाकः पृथक् विशेष्यः, व्रजनक्रिया पृथक् विशेष्या। अतः एक विशेष्यक विशिष्टार्थबोधजनकत्वं समूहे नास्तीति कृत्वा अत्र एकं वाक्यं न भवति, अपितु पचतीति पृथक् वाक्यार्थः अस्य भवति, व्रजति इत्यस्य पृथगेव वाक्यार्थः इति मूले प्रोक्तमासीत् वैयाकरणदिशा। अत्र अस्माभिः इदानीं विचारणीयं। तत्र उक्तं नैयायिकानां मतं यदि अङ्गीक्रियते तदा अत्र एकवाक्यत्वं स्यात्। कथं स्यात् अत्र प्रतिपादयामि। भवन्तः जानन्तेव नैयायिकानां मतं। नैयायिकास्तावत् सर्वत्रैव प्रथमान्तार्थमुख्यविशेष्यकः शाब्दबोधः अङ्गीक्रियते इति वैयाकरणैः उद्घोष्यते। यद्यपि सर्वथा इदं सत्यं नास्ति। सर्वत्र नैयायिकैः प्रथमान्तार्थमुख्यविशेष्यकः शाब्दबोधः अङ्गीक्रियते इति न, अपितु क्वचित् कृतिमुख्यविशेष्यकः, क्वचित् प्रथमान्तार्थमुख्यविशेष्यकः, क्वचित् क्रियामुख्यविशेष्यकः शाब्दबोधोऽपि अङ्गीकृतः। किन्तु यत्र यत्र अस्माभिः वैयाकरणैः तेषां खण्डनं क्रियते तत्र तत्र नैयायिकानां मते प्रथमान्तार्थमुख्यविशेष्यकः शाब्दबोधः सर्वत्र भवतीति मत्वा क्रियते। अस्तु, तथैव कुर्मः। अत्र वस्तुतः न केवलं नैयायिकानां खण्डनं, भवन्तः पश्यन्तु, अत्र मतद्वयस्य खण्डनमस्ति। एकं यन्मतं वर्तते सर्वत्र प्रत्ययार्थस्य प्राधान्यं तन्मतेपि पचति व्रजति इत्यस्य एकवाक्यत्वं स्यात्। पुनश्च नैयायिकानां यत् प्रसिद्धं मतं तन्मतेपि एकवाक्यत्वं स्यात्। नैयायिकानां मते कथम् एकवाक्यत्वं तत्पूर्वम् अहं वदामि। इदानीं
भवतां सर्वेषां कृते पूर्वं नैयायिकानां मते कुत्र कुत्र कथं शाब्दबोधः पूर्वमहं वर्णयामि, अनन्तरम् अत्र दूषणं भवन्तः पश्यन्तु। यतो हि न्यायरीत्यापि शाब्दबोधः अस्माभिः अवश्यम् अवगन्तव्यः। मन्येऽहं भवतां शाब्दबोधप्रक्रिया ज्ञाता, किन्तु तत्र अवश्यं केचन विषयाः सन्ति ये अवगता भवेयुः। अतः तं विषयम् अधिकृत्य पूर्वं न्यायमतदिशा शाब्दबोधम् अहं विवेचयामि। पश्यतु, एकैकं वाक्यं गृहीत्वा प्रायेण 5 वाक्यानि गृहीत्वा अहं वदामि इदानीम्। अत्यन्तं प्रसिद्धं वाक्यं न्यायदर्शने सर्वत्र प्राप्यते, अस्माभिरपि उच्यते। यथा चैत्रः पचति इति वाक्यात् प्रथमान्तार्थ मुख्य विशेष्यकः शाब्दबोधः इदानीं क्रियते, किन्तु शाब्दबोधः कथं भवति इति पूर्वं मया उक्तं। पूर्वं पदानि वक्तव्यानि, अनन्तरं पदार्थाः वक्तव्याः, अनन्तरं तेषां पदार्थानां परस्परं सम्बन्धः वक्तव्यः, तदा एव शाब्दबोधस्य पर्यवसानं। नो चेत् तत्र एकत्र कृत्वा उच्यते चेत् बोद्धॄणां तथा बोधो न जायते। अतः पूर्वं चैत्रः पचति इति लघुवाक्यम्, अस्मिन् वाक्ये सक्तानि पदानि कति सन्ति इति अस्माभिः पूर्वं ज्ञेयम्। चैत्रः इत्यत्र चैत्र प्रकृतिः एकं पदं, सुप्रत्ययः द्वितीयं पदं, पचति इत्यत्र पच धातुः ति प्रत्ययश्च पदद्वयं वर्तते। आहत्य अस्मिन् वाक्ये 4 पदानि इदानीम् अस्माभिः अवलोक्यन्ते। पदार्थाः के सन्ति तर्हि पश्यतु। यथा नैयायिकाः जातिविशिष्टे व्यक्तौ पदस्य शक्तिम् अङ्गीकुर्वन्ति, अतः न केवलं जातौ, अतः चैत्रपदस्य चैत्रो अर्थः, चैत्रत्वविशिष्टः चैत्रः चैत्रपदस्य अर्थः। सुप्रत्ययार्थः एकत्वम् अत्र विवादो नास्ति। नैयायिकैः व्युत्पत्तिवादे यथा गदाधरेण प्रतिपादितं तत्र सुविभक्त्यर्थः एकत्वं संख्या सुप्रत्ययार्थः तत्र अंगीकृतः वर्तते। अतः एकत्वरूपः अर्थः सुप्रत्ययार्थः अंगीकृतः नैयायिकैः। एवञ्च सुप्रत्ययार्थः एकत्वं प्रकृत्यर्थे चैत्रपदार्थे तत्र विशेषणं भवति। सामान्यतः समवायेन उच्यतां, किन्तु तद्विषये महान् कश्चन विचारः वर्तते। संख्यायाः केन सम्बन्धेन प्रकृत्यर्थे अन्वयः। अस्तु, अतः चैत्रः इति पदद्वयात् प्रकृतिप्रत्ययाभ्याम् एकत्वविशिष्टः चैत्रः इति ज्ञायते। पुनः पचति इत्यत्र पच धातुः ति प्रत्ययः। पच धातुः यथा प्राचीनैः वैयाकरणैः धातोः फले व्यापारे च खण्डशक्तिः अङ्गीक्रियते, तथैव नैयायिकैः नव्यैः अन्ते बहुविचारानन्तरं धातोः फले व्यापारे च शक्तिः अङ्गीकृता। एवञ्च पच धातोः विक्लित्तिरूपे फले व्यापारे च पच धातोः शक्तिः इति नव्यानां नैयायिकानां मतं। यद्यपि प्राचां नैयायिकानां मते व्यापारमात्रं धात्वर्थः इदमपि मतं व्युत्पत्तिवादे प्राप्यते, किन्तु मास्तु। इदानीं पच धात्वर्थः विक्लित्तिः व्यापारश्च। पुनः पचति इत्यत्र ति प्रत्ययः। ति प्रत्ययार्थः वक्तव्यः। ति प्रत्ययः वर्तमानकाले, अतः वर्तमानकालः ति प्रत्ययार्थः इत्यत्र विवादः नास्ति। पुनश्च एकत्वमर्थः इत्यत्रापि विवादः नास्ति, यतोहि ति प्रत्ययः अपि एकवचनसंज्ञकः, अतः एकत्वमर्थः। किन्तु
लह कर्मणि च भावे चाकर्मकेभ्यः इति सूत्रे कर्तरि कृत इति सूत्रात् कर्तरि इति पदम अनुवर्तते। वैयाकरणाश्च यथा श्रुतम् अर्थं प्रतिपादयन्ति। कर्तृपदेन कर्तृबोधः धर्मिणः बोधः अतएव कर्तृरूपे अर्थे ति प्रत्ययस्य शक्तिः इति वैयाकरणाः। ते वदन्ति नैयायिकाः कर्तृशब्दः भावप्रधानः, अतः कर्तृ अर्थात कर्तृत्वं। कर्तृत्वं नाम कृतिः। कथं कृतिः? तन्मते कर्तानां कृतिमान्। अतः कर्तृपदस्य कृतिमान अर्थः। यदा कर्तृशब्दात् त्वप्रत्ययः तदा त्वप्रत्ययस्य या प्रकृतिः कर्तृशब्दः तदुपस्थापितः अर्थः कृतिमान अर्थः तत्र प्रकारीभूतः अर्थः कृतिः सा कृतिरेव कर्तृत्वम्। अतः कर्तृत्वे यदा ति प्रत्ययः तदा कृतिरेव ति प्रत्यय वाच्या इति फलति। आहत्य इदानीं किं लब्धं मया? न्यायमते ति प्रत्ययस्य अर्थत्रयम्। कृतिः वर्तमानकालः एकत्वम्। एतावन्तः पदार्थाः ति पदेन इदानीं लब्धाः। अन्वयः कथं भवति? ते नैयायिकाः वदन्ति पच धात्वर्थः विक्लित्तिरूपं फलम् अनुकूलत्वसम्बन्धेन पचधात्वर्थे व्यापारे अन्वेति। पचधात्वर्थः व्यापारश्च पुनः अनुकूलत्वसम्बन्धेन ति प्रत्ययार्थे कृतौ अन्वेति। कृतिः पुनः कुत्र गच्छति? तदा ते वदन्ति प्रथमान्तार्थः यः वर्तते तस्मिन्नेव कृतेः समवाय संबंधेन अन्वयः भवति। कुतः? कृतिः शरीरव्यापारः नास्ति, चेष्टा नास्ति, अपितु कृतिः गुणः। गुणस्तावत् आत्मनि चैत्रे समवाय संबंधेन तिष्ठति। अतः ति प्रत्यार्थः कृतिः समवाय संबंधेन प्रथमान्तार्थे एकत्व विशिष्टे चैत्रे अन्वेति। पुनः ति प्रत्यार्थः संख्या कुत्र अन्वेति? यद्यपि अस्माभिः भवद्भिः सर्वत्र उच्यते ति प्रत्यार्थः एकत्वं प्रथमान्तार्थे अन्वेति। अन्वयं च कृत्वा अस्माभिः शाब्दबोधः उच्यते विक्लित्तिजनकः यः व्यापारः तज्जनिका या कृतिः तदाश्रयः एकत्व विशिष्टः चैत्रः। पुनः पदार्थद्वयस्य विवेचनम् अस्माभिः प्रायेण न क्रियते। ति प्रत्यार्थस्य कालस्य कुत्र अन्वयः? एकः विषयः ध्यानेन भवद्भिः श्रोतव्यम्। इदानीं ति प्रत्यार्थः वर्तमानकालः न्यायमते कुत्र अन्वेति? एकः विषयः। द्वितीयः विषयः एकत्व संख्या द्वाभ्याम् उपस्थिता वर्तते। ति प्रत्ययेनापि एकत्व संख्या उच्यते। चैत्रः इत्यत्र सुपदेनापि एकत्व संख्या उच्यते। इदानीं कस्य तात्पर्यग्राहकत्वं, कस्य साधुत्वार्थकत्वं, कस्य वाचकत्वं कल्पनीयम् इति शंका भवति। अत्र संदेहः नास्ति। व्युत्पत्तिवाद ग्रंथं भवन्तः पश्यन्तु। तत्र गदाधरः लिखति आख्यातैक वचनस्य एवं तत्र पंक्तिः वर्तते। पंक्तिरपि अहं वदामि। आख्यातैक वचनस्य संख्यार्थकत्वे विवदन्ते निष्कर्षानुसारिणः। निष्कर्षानुसारिणः नैयायिकाः आख्यातैक वचनस्य संख्यार्थकत्वे विवदन्ते। अर्थात इदानीं पर्यन्तं यदधीतं तत्र किञ्चित् संशोधनं कार्यं। किमस्ति तत्र पचति इत्यत्र ति प्रत्यार्थः एकत्वं नास्ति। अत्र ति प्रत्ययस्य केवलम् अर्थद्वयमेव अङ्गीक्रियते नैयायिकैः।
यतो हि चैत्रगतम् एकत्वम् इदानीं ब्रुवाणः तत्र सुप्रत्ययः विद्यते। एवञ्च इदानीम् इदमेव केवलं वक्तव्यं, वर्तमानकालः ति प्रत्यार्थे कृतौ अन्वेति, ति प्रत्यार्थ संख्यायाः न कुत्रापि अन्वयः। संख्यार्थकत्वम् अत्र नैव अंगीकार्यम् आवश्यकता एव नास्ति, किंच दोषोऽपि वर्तते, अहं वक्ष्यामि। अतः इदानीं किं जातं पश्यन्तु, अत्र एकत्व संख्या चैत्रपदोत्तर सुप्रत्ययेन उच्यते, न तु पचति इत्यत्र ति प्रत्ययेन। एवञ्च व्युत्पत्तिवाद ग्रन्थानुसारेण चैत्रः पचति इति वाक्यस्य निष्कृष्टः शाब्दबोधः इदानीं भवति। विक्लित्तिजनकः यः व्यापारः तज्जनिका वर्तमानकालिकी या कृतिः तदाश्रयः एकत्वविशिष्टः चैत्रः इति प्रथमान्तार्थ मुख्य विशेष्यकः शाब्दबोधः जातः। पुनरेकवारं वदामि, पचधात्वर्थः विक्लित्तिः अनुकूलत्व संबंधेन व्यापारे, यतो हि यदा शारीरव्यापारः अस्माभिः क्रियते तेन व्यापारेण तण्डुले विक्लित्तिर्जायते। अतः विक्लित्तिः जन्या तज्जनकः फुत्कारादि व्यापारः। किंतु शरीरे व्यापारः कदा भवति, यदा आत्मनि प्रवृत्तिर्जायते, कृतिर्जायते, कश्चन यत्नः गुणः आत्मनि भवति, तेन गुणेन शरीरे कश्चन व्यापारः, तेन व्यापारेण पुनः तण्डुलादौ फलं जन्यते। अतः क्रमः वर्तते, कृतिजन्यः व्यापारः, व्यापारजन्यं फलं। पुनः इतः यदि गच्छामः तदा फलजनकः व्यापारः, व्यापारजनिका कृतिः, एवं स्थितिः वर्तते। अतः धात्वर्थः फलम् अनुकूलत्व संबंधेन व्यापारे, व्यापारस्य अनुकूलत्व संबंधेन ति प्रत्यार्थे कृतौ। वर्तमानकालः यद्यपि वैयाकरणनये धात्वर्थ व्यापारे विशेषणं, किंतु नैयायिकानां नये ति प्रत्यार्थः वर्तमानकालः तावत् कृतौ अन्वेति। कृतिश्च पुनः प्रथमान्तार्थे अन्वेति। सुप्रत्यार्थः तस्मिन्नेव प्रथमान्तार्थे चैत्रे अन्वेति। अन्ते सर्वापेक्षया मुख्यः भवति चैत्रः, स च प्रथमान्तार्थः। अतएव नैयायिकाः उद्घोषयन्ति प्रथमान्तार्थ मुख्य विशेष्यकः शाब्दबोधः। एवञ्च चैत्रः पचति इति वाक्यात् प्रथमान्तार्थ मुख्य विशेष्यकः शाब्दबोधः प्रामाणिकः शाब्दबोधः। तं ग्रन्थं दृष्ट्वा अयं शाब्दबोधः मया सम्पादितः। एकः विषयः मया प्रोक्तः, तद्विषये चर्चा अत्र करणीया। भवन्तः सर्वे निवेद्यन्ते, दिनद्वये वस्तुतः शाब्दबोध विषये बहवः विषयाः वक्तव्याः सन्ति। अत्र एकः विषयः मया प्रोक्तः, ति प्रत्यार्थः एकत्वं, चैत्रपदोत्तर सुप्रत्यार्थः एकत्वं। तत्र आख्यातैकवचनस्य एकार्थकत्वं नैयायिकैः नाङ्गीकृतं, किन्तु चैत्रपदोत्तरा या सुविभक्तिः तस्याः एकार्थकत्वम् अंगीकृतं। कथं, किं प्रमाणं? तत्रैव एकः प्रयोगः दत्तः वर्तते गदाधरेण। चैत्रेण दृष्टः घटः, पश्यतु, चैत्रेण दृष्टः घटः। अत्र घटपदार्थे इदानीम् एकः प्रयोगः। हेलो, हाँ गुरुजी, बोलिए बोलिए, सुनाई दे रहा है। हाँ, लाइव आ रहा है इस समय? लाइव देखिए आ रहा है कि नहीं? हाँ, शायद आ रहा है। लाइव देखिए एक बार, आ रहा है कि नहीं? हाँ, आ रहा। ठीक। हाँ, तत्र चैत्रेण दृष्टः घटः इत्यत्र पश्यतु, यदि आख्यातैकवचनस्य संख्यार्थकत्वम् अंगीक्रियते तदा संगतिर्न भवति। चैत्रेण दृष्टः घटः इत्यत्र घटपदार्थे एकत्वं प्रतिपादनीयं, किन्तु अत्र आख्यात पदं नास्ति, तिगंत पदं नास्ति,
यतः तिगन्तपदं विनापि नैयायिकैः वाक्यम् अङ्गीक्रियते। अत्र इदानीं घटे एकत्वं यदि प्रतिपादनीयं तच्च एकत्वम् आख्यातैकवचनेन प्रतिपादयितुं न शक्यते। अतः अगत्या घटपदोत्तराया सुविभक्तिः तया सुविभक्तया घटे एकत्वं प्रतिपादनीयम्। एवञ्च सुप्रत्ययस्य अगत्या एकार्थकत्वम् अत्र यदि अङ्गीकार्यं तर्हि चैत्रः पचति इत्यादिषु स्थलेषु अपि एकार्थकत्वम् एकत्ववाचकत्वं सुप्रत्ययस्यैव अङ्गीकार्यम् इति नैयायिकाः वदन्ति। किन्तु अत्र बहवः विषयाः सन्ति यस्मिन् विषये अस्माभिः चर्चा प्रायेण न क्रियते। किन्तु अन्यदपि ते वदन्ति यत्र आख्यातैकवचनं नास्ति अपि तु द्विवचनं बहुवचनं वर्तते तत्र तु आख्यातस्यैव द्वित्वार्थकत्वम् अङ्गीकार्यम्। वाक्यद्वयमहं वदामि, पश्यतु। पचतः चैत्रमैत्रौ, अत्र द्वित्वं द्वाभ्यां वक्तुं शक्यते। आख्यातेनापि तस् प्रत्ययेन द्वित्वम् उच्यते। चैत्रमैत्रौ इत्यत्र औ इत्यनेनापि द्वित्वम् उच्यते। किन्तु पचतः चैत्रः मैत्रः यदि एकवचनप्रयोगः चैत्रः मैत्रः इत्यत्र पचतः इत्यत्र द्विवचनप्रयोगः तदा द्वित्वं केन प्रतिपाद्यते। अतः ईदृशे स्थले तत्र द्विवचनसंज्ञकेन आख्यातप्रत्ययेन द्वित्वं बहुवचनसंज्ञकेन अन्ति इत्यादि प्रत्ययेन बहुत्वं प्रतिपाद्यते। अतः अत्र संख्यार्थकत्वं तत्र द्विवचनसंज्ञकस्य आख्यातस्य बहुवचनसंज्ञकस्य आख्यातस्य अङ्गीक्रियते। किन्तु चैत्रः पचति यत्र एकवचनसंज्ञकः ति प्रत्ययः तस्य ति प्रत्ययस्य संख्यार्थकत्वं तैः नव्यैः नैयायिकैः नाङ्गीक्रियते। एवञ्च चैत्रः पचति इत्यत्र पचति इत्यत्र ति प्रत्ययार्थः केवलं कृतिः कालश्च द्वौ अर्थौ वर्तेते। किन्तु पचतः इत्यत्र तस् प्रत्ययस्य त्रयः अर्थाः, पचन्ति इत्यत्रापि झि प्रत्ययस्य त्रयः अर्थाः भवन्ति। एवं भवद्भिः सर्वैर्ज्ञेयम्। अस्माभिः न केवलम् एवमेव प्रोच्यते अपि तु सर्वं ग्रन्थं दृष्ट्वा दर्शं किञ्चित् भवतां कृते निवेदितं। पुनः अत्र क्लेशः नास्ति। यत्र कुत्रापि शाब्दबोध प्रक्रिया नैयायिक दिशा उच्यते केवलं कर्तृप्रत्ययस्थलम् आदाय अस्माभिः शाब्दबोध प्रक्रिया प्रदर्श्यते। कर्म प्रत्ययस्थले कीदृशः बोधः प्रायेण अस्माकं छात्राणां ज्ञानं न भवति। यत्र वस्तुतः क्लेशः वर्तते तादृशं स्थलम् अस्माभिः त्यज्यते। केवलं चैत्रः पचति, रामः गच्छति, चैत्रः पठति ईदृशानि तत्र कर्तृप्रत्ययघटितानि वाक्यानि प्रदर्श्यन्ते। किन्तु कर्मप्रत्ययस्थले कीदृशः शाब्दबोधः इदानीम् अवगन्तव्यः न्यायदिशा। तत्र पश्यतु, एकं वाक्यमस्ति, चैत्रेण तण्डुलः पच्यते। इदं वाक्यं वर्तते। वैयाकरणदिशा वाक्यार्थः भवद्भिः सर्वैः अवगतः अनुभूतः। न्यायदिशा कथं शाब्दबोधः। अतएव पूर्वं यदा शाब्दबोधप्रक्रिया विवेचनीया, विवेचनात् प्राक् अस्माभिः पदानि पदार्थाः सम्बन्धाः अवगन्तव्याः। अत्रापि पश्यतु, चैत्रेण तण्डुलः पच्यते इत्यत्र चैत्रेण यत् सुबन्तं पदं वर्तते न्यायदिशा तत्र पदद्वयं सक्तं पदं। चैत्रेति प्रातिपदिकं प्रकृतिः ता विभक्तिः इमे द्वे पदे न्यायदिशा वर्तेते।
शाब्दबोध प्रक्रियायाम् अस्माकं दिशा अपि वक्तुं शक्यते। अतः द्वे पदे पुनः तण्डुलः इत्यत्रापि पदद्वयं तण्डुल प्रकृतिः सुप्रत्ययः। एवमेव पच्यते इत्यत्रापि पच धातुः एकं पदं ते प्रत्ययः द्वितीयं पदम् आहत्य षट् पदानि अत्र वाक्ये अस्माभिः अवलोक्यन्ते। के पदार्थाः इदानीं सन्ति पदार्थाः अवगन्तव्याः, अनन्तरं सम्बन्धः अवगतश्चेत् वाक्यार्थः अवगतः, शाब्दबोधः जातेव। इदानीं पश्यतु, चैत्रेण इत्यत्र न्यायमते ता प्रत्ययः मनमते वैयाकरणदिशा कर्तरि जातः, किन्तु न्यायदिशा कर्तृत्वे। अतः अत्र ता प्रत्ययस्य कृतिः अर्थः कर्तृत्वम् अर्थः पुनश्च एकत्वम् अर्थः। अन्वयः कथं भवति? प्रत्यार्थः संख्या सर्वत्र प्रकृत्यर्थ विशेषणतया भासते, अतः एकत्वं चैत्रपदार्थे प्रकारतया विशेषणतया अन्वेति। चैत्रस्तावत् कृतौ तृतीयार्थे अन्वेति। कः सम्बन्धः? केन सम्बन्धेन अन्वेति? तदा उच्यते, सर्वदा मया उक्तं सम्बन्धः पदार्थयोः योग्यतानुसारेण क्रियते। अत्र कृतिः चैत्रे विद्यते, चैत्रे उत्पद्यते गुणः, अतः चैत्रवृत्तिः कृतिः। अतः चैत्रपदार्थस्य तृतीयार्थे कृतौ वृत्तित्वसम्बन्धेन निष्ठत्वसम्बन्धेन आधेयत्वसम्बन्धेन वा अन्वयः वक्तुं शक्यते। आधेयत्वं निष्ठत्वं वृत्तित्वम् इत्यनर्थान्तरं समानार्थकम्। अतः चैत्रपदार्थस्य तृतीयार्थे कृतौ वृत्तित्वसम्बन्धेन अन्वयः। अतः चैत्रेण इति पदद्वयेन बोधः भवति एकत्वविशिष्ट चैत्रवृत्तिः कृतिः इति बोधो जायते। पुनः अग्रे किमस्ति? पच्यते इति पदं वर्तते, अत्रैव विवादः। इदानीं पच धात्वर्थः विक्लित्तिः व्यापारश्च, पुनः ते प्रत्ययः कर्मणि विहितः, तत्र तद्दिशा कर्मपदं भावप्रधानम्, अर्थात् कर्म इत्यस्य कर्मत्वम् अर्थः। तत्र कर्म इत्यस्य को अर्थः? फलाश्रयः कर्म। कर्मत्वन्नां किं तदा आयाति त्वप्रत्ययस्य या प्रकृतिः कर्मनिति पदं कर्मनिति प्रातिपदिकं तदुपस्थापितः अर्थः फलाश्रयः फलविशिष्टः, तत्र प्रकारीभूतो अर्थः फलम्, अतः फलमेव कर्मत्वम् इत्यायाति। एवञ्च इदानीं ते प्रत्ययस्य न कृतिः अर्थः, अपितु ते प्रत्ययेन कर्मत्वं फलम् उच्यते न्यायदिशा। पुनः वर्तमानकालः एकत्वम् एतत् प्रतिपादितम्। एकत्वम् आख्यातैकवचनस्य अर्थः अस्ति न वा इत्यत्र इदानीं विवादः समाप्तः। यतोहि यत्र किञ्चित् प्रथमान्तं पदं वर्तते तत्र सुप्रत्ययवाच्यमेव एकत्वम् आख्यातस्य एकत्वे शक्तिः नाङ्गीक्रियते सामान्यतः नैयायिकैः। एवञ्च अत्रापि ते प्रत्ययेन अर्थद्वयमेव आगतं, फलं वर्तमानकालश्च। इदानीं पुनः चिन्ता। पश्यतु, तत्र पच धात्वर्थः विक्लित्तिः अनुकूलत्वसम्बन्धेन पच धात्वर्थे व्यापारे अन्वेति। एवञ्च विक्लित्तिजनकः व्यापारः एवं जातम्। पुनः इदानीं ते प्रत्यार्थः पुनरपि फलं विक्लित्तिः। तर्हि फलद्वयस्य भानं कैश्चित् नैयायिकैः अङ्गीक्रियते। यैस्तावत् अङ्गीक्रियते तन्मतानुसारेण विक्लित्तिजनक व्यापारजन्य फलम् इति बोधः। फलस्य कुत्र अन्वयः?
तदा तण्डुलः इति प्रथमान्तं पदं। तण्डुलः इत्यत्रापि पदद्वयं, तण्डुलेति प्रातिपदिकं सुप्रत्ययश्च। तत्र तण्डुलपदस्य ज्ञायते तण्डुलः अर्थः, सुप्रत्ययस्य तण्डुलः इत्यत्र सुप्रत्ययस्य एकत्वमर्थः, तण्डुलेति प्रातिपदिकस्य तण्डुलः अर्थः। अत्रापि प्रत्ययार्थः संख्या एकत्वं प्रकृत्यर्थे तण्डुले अन्वेति। एवञ्च एकत्वविशिष्टः तण्डुलः इति बोधः। पुनः तस्मिन्नेव तण्डुलपदार्थे प्रथमान्तार्थे ते प्रत्ययार्थस्य फलस्य विक्लितेः अन्वयः भवति। एवञ्च शाब्दबोधः पश्यतु। चैत्रेण इत्यस्य बोधः जातः एकत्वविशिष्टः यः चैत्रः तद्वृत्तिः कृतिः। पुनः ताप्रत्यार्थस्य कृतेः कुत्र अन्वयः भवद्भिः ज्ञायते एव। यदा आत्मनि कृतिः उत्पद्यते तया कृत्या जन्यः शारीरव्यापारः चेष्टाजन्या भवति। अतः ताप्रत्यार्थः कृतिः जन्यत्वसम्बन्धेन धात्वर्थव्यापारे कर्मप्रत्ययस्थले अन्वेतीति नैयायिकाः। एवञ्च इदानीं पश्यतु, एकत्वविशिष्टः यः चैत्रः तद्वृत्तिः या कृतिः तज्जन्यः विक्लित्तिजनकः यः व्यापारः तज्जन्या या विक्लितिः तदाश्रयः एकत्वविशिष्टः तण्डुलः इति बोधः जायते। प्रथमान्तार्थ मुख्य विशेष्यकः। अत्र एका एव असङ्गतिः प्रतीयते। धातुनापि फलं प्रतिपाद्यं, ते प्रत्ययेनापि फलं प्रतिपाद्यम्। ईदृशे शाब्दबोधे फलस्य द्वेधा भानम्, एकत्र व्यापार विशेषणतया अपरत्र प्रथमान्तार्थ विशेषणतया। अतः द्वेधा भानम् अत्र फलस्य वर्तते। पुनरेकवारं शाब्दबोधम् अहं वदामि। केवलं पदार्थः। तत्र चैत्रेण इत्यत्र टा प्रत्यार्थः कृतिः एकत्वं, चैत्रपदस्य चैत्र अर्थः, तस्मिन् प्रकृत्यर्थे चैत्रे एकत्वं समवायसम्बन्धेन अन्वेति। एकत्वविशिष्टः चैत्रः, चैत्रस्तावत् वृत्तित्वसम्बन्धेन कृतौ अन्वेति। ता प्रत्यार्थः कृतिः जन्यत्वसम्बन्धेन धात्वर्थव्यापारे, तस्मिन्नेव व्यापारे पचधात्वर्थः फलं विक्लितिः अनुकूलत्वसम्बन्धेन अन्वेति। पुनः व्यापारस्य ते प्रत्यार्थे फले विक्लितौ जन्यत्वसम्बन्धेन अन्वयः। विक्लितेश्च पुनः प्रथमान्तार्थे तण्डुले आश्रयतासम्बन्धेन अन्वयः भवति। तस्मिन्नेव तण्डुले तण्डुलपदोत्तरसुप्रत्यार्थः एकत्वम् अन्वेति। एवञ्च अत्र शाब्दबोधः भवति। एकत्वविशिष्टः यः चैत्रः तद्वृत्तिः या कृतिः तज्जन्यः विक्लित्तिजनकः यः व्यापारः तादृशव्यापारजन्या या विक्लित्तिः तदाश्रयः एकत्वविशिष्टः तण्डुलः इति बोधः जायते। अत्र फलस्य द्वेधा भानम् अस्मिन् मते वर्तते। अत्र एकः क्लेशः, यः क्लेशः सर्वदा वयं परित्यज्य पाठयामः। नैयायिकानां मते कालान्वय विषये महान् श्रमः, विवादः इति नाहं वदामि। यथा वैयाकरणानां मते सर्वत्र कालः व्यापारे अन्वेति, सच व्यापारः प्रधानतया भासते अप्रधानतया वा भासते, सर्वदा सर्वत्र धात्वर्थ व्यापारे कालान्वयः इति वैयाकरणाः वदन्ति। नैयायिकाः अनुभवैकशरणाः, अनुभवः एव तेषां शरणं, ते तथा न वदन्ति। ते वदन्ति भो अत्र कालः कुत्र गच्छेत् इति प्रश्नः। चैत्रः पचति, अत्र कर्तृप्रत्ययस्थले जेन प्रत्ययेन
कालः उपस्थापितः तेनैव प्रत्ययेन कृतिः उपस्थापिता तस्यां कृतौ कालान्वयः घटते इति कृत्वा कालान्वयः कर्तुं शक्यते। किन्तु कर्म प्रत्ययस्थले ते प्रत्ययेन कृतिः नैव उच्यते। कृतिः तावत् चैत्रेण इत्यत्र टा प्रत्ययेन कृतिः प्रोक्ता ते प्रत्ययेन धातुना वा अत्र कृतिः नैव प्रतीयते। अतः कालः कुत्र गच्छेत् तदा ते वदन्ति यत्र स्ववाचक प्रत्यार्थे कालान्वयः न संभवति तदा स्ववाचक प्रत्यय प्रकृत्यर्थे व्यापारे कालान्वयः। एवंच अत्र ध्येयं भवद्भिः कर्तृप्रत्ययस्थले वर्तमानकालस्य नैयायिकानां मते प्रत्यार्थे कृतौ अन्वयः भवति। तदा शाब्दबोधः मया प्रोक्तः। कर्म प्रत्ययस्थले वर्तमानकालः धात्वर्थ व्यापारे अन्वेति। एवंच अत्र शाब्दबोधः पुनरेकवारं वदामि कालान्वयं कृत्वा। शाब्दबोधः इदानीं भवति एकत्व विशिष्टः जः चैत्रः तद्वृत्तिर्या कृतिः तज्जन्यः विक्लित्तिजनकः वर्तमानकालिकः यः व्यापारः यथा वैयाकरणैः व्यापारे अन्वयः कृतः वर्तमानकालिकः यः व्यापारः तज्जन्या या विक्लित्तिः तदाश्रयः एकत्व विशिष्टः तण्डुलः इति बोधः जायते। क्वचित् क्वचित् इदमपि मतं श्रुतं दृष्टं मया स्मर्यते। तत्र केचित् नैयायिकाः इदमपि मतम् अस्माभिः क्वचित् श्रुतं भवद्भिरपि द्रष्टव्यं कर्तृप्रत्ययस्थले ति प्रत्यार्थे कृतौ कालान्वयः यत्र कर्म प्रत्ययस्थलमस्ति तत्र अगत्या तत्र प्रत्यार्थस्य कालस्य चैत्रेण इत्यत्र ता प्रत्ययेन उपस्थापिता या कृतिः तस्यां कृतौ एव कालान्वयः। किन्तु अत्र एकस्य नियमस्य बाधः अस्ति। प्रत्ययानां स्वप्रकृत्यर्थे अन्वयः प्रकृत्यर्थान्वित स्वार्थबोधकत्वं प्रत्ययानाम् अत्र प्रकृते स्ववाचक प्रत्यार्थेपि अन्वयः नास्ति न वा प्रकृत्यर्थे धात्वर्थेपि अन्वयो नास्ति अपितु अन्येन पदेन ता विभक्तिरूपेण पदेन उपस्थापितायां कृतौ कालान्वयः क्वचित् क्वचित् उक्तः वर्तते। किन्तु तत्र धात्वर्थे व्यापारे अन्वयः यत्र स्ववाचक प्रत्यार्थे कृतौ कालान्वयः न संभवति तत्र स्वप्रकृतिभूत धात्वर्थे व्यापारे कालान्वयः क्रियते। एवंच चैत्रेण तण्डुलः पच्यते इति वाक्यात् ईदृशः बोधः। किन्तु अस्मिन् बोधे एकः क्लेशः वर्तते। यथा मया प्रतिपादितं पूर्वं फलस्य द्वेधा भानं धातुनापि फलस्य प्रतीतिः प्रत्ययेनापि फलस्य प्रतीतिः अतएव अत्र अन्ये वदन्ति अत्र कर्मत्वं नाम नैव फलम् अपितु आश्रयत्वमात्रम्। अर्थात पच्यते इत्यत्र ते प्रत्ययेन कर्मणि विहितेन फलं नोच्यते अपितु आश्रयतामात्रम् उच्यते। एवंच फलस्य इदानीं द्वेधा भानं नास्ति। अन्वयः सुकरः। इदानीं यदि आश्रयत्वमर्थः तदा पच धात्वर्थः विक्लितिः अनुकूलत्व संबंधेन धात्वर्थ व्यापारे धात्वर्थ व्यापारस्य निरूपित एवमस्ति। अस्मिन् कल्पे एवं न कर्तव्यं। किमस्ति पच धातोः फले व्यापारे च खण्डशक्तिः। अतः कर्म प्रत्ययस्थले नैयायिकैः विशेष्य विशेषण भावस्य व्यत्यासः क्रियते। अत्र धात्वर्थः फलं प्रधानं भवति धात्वर्थः व्यापारस्य विशेषणम्। एवंच धात्वर्थः व्यापारः जन्यत्व संबंधेन विक्लित्तिरूपे फले अन्वेति विक्लित्तिरूपं फलं निरूपितत्व संबंधेन ते प्रत्यार्थे आश्रयतायाम् अन्वेति आश्रयतायाश्च स्वरूप संबंधेन प्रथमान्तार्थे तण्डुल पदार्थे अन्वयः भवति। कालस्तावत् अत्र धात्वर्थ व्यापारे। एवंच
अस्मिन् मते शाब्दबोधः कथं भवति एकवारं वदामि। अत्र शाब्दबोधः एकत्वविशिष्टः यः चैत्रः तद्वृत्तिः या कृतिः तज्जन्यः वर्तमानकालिकः जः व्यापारः तज्जन्या या विक्लितिः तन्निरूपिता या आश्रयता तादृशाश्रयतावान् एकत्वविशिष्टः तण्डुलः इति प्रथमान्तार्थ मुख्य विशेषकः शाब्दबोधः जायते। एवमेव बहुषु स्थलेषु कालस्य नैयायिकैः प्रत्यार्थे अन्वयं विहाय धात्वर्थे एव अन्वयः कृतः। विशिष्य कुत्र चैत्रः जानाति, चैत्रः इच्छति, चैत्रः करोति इत्यादिषु स्थलेषु कालस्य धात्वर्थे एव अन्वयः। कथं पश्यतु। बहूनां वाक्यानां योजनं कृत्वा अस्माभिः शाब्दबोधप्रक्रिया प्रदर्श्यते। कारणमस्ति शाब्दबोधप्रक्रियायां सर्वत्र ग्रन्थेषु द्वित्राणि वाक्यानि आदाय शाब्दबोधः कृतः वर्तते। शाब्दबोधप्रक्रिया महती प्रक्रिया। शाब्दबोधविषये अवश्यम् अस्माभिः कश्चन यत्नः विधेयः। न्यायेपि नैके विषयाः सन्ति, तान् विषयान् तत्र तत्र ते पाठयन्ति, किन्तु आहत्य कीदृशः बोधः अस्माभिः अवश्यमेव कश्चन तादृशः विभागः स्थापनीयः। यतो हि यथा व्याकरणं मीमांसाशास्त्रं न्यायशास्त्रं तद्वदेव एकं शाब्दबोधशास्त्रम् अतिरिक्तमेव शास्त्रम्। अत्र किञ्चित् किञ्चित् शाब्दबोधप्रक्रिया अस्माभिः ज्ञायते, नैव सा प्रक्रिया पर्याप्ता। अतः काञ्चित् वाक्यानि इदानीं वदामि। पश्यतु अत्रापि किं भवति। चैत्रः जानाति इत्यत्र ज्ञाधात्वर्थः केवलं ज्ञानं न्यायमते। पुनः ति प्रत्यार्थः कृतिः न भवति, यतो हि कृति ज्ञानजनिका कृतिः नास्ति, अपितु ज्ञानजन्या एव कृतिः। तत्र एकं वाक्यं सर्वदा अस्माभिः भवद्भिः गुरुमुखात् श्रूयते, जानाति इच्छति यतते, अर्थात ज्ञानजन्या भवेद् इच्छा, इच्छाजन्या भवेत् कृतिः इति श्रूयते। इदमपि कारणं नास्ति। अत्र यद्यपि नैयायिकाः एवं वदन्ति, भो यदि अन्वयः एव इष्टः तर्हि जानाति इत्यत्र ति प्रत्यार्थः कृतिः भवेत्। ज्ञानस्य अनुकूलत्वसम्बन्धेन अन्वयः न सम्भवति, जन्यत्वसम्बन्धेन अन्वयः कर्तुं शक्यते, कर्तुं स्यादेव। कथं भवता उच्यते यत् तत्र ज्ञानजनिका कृतिर्नास्ति इति कृत्वा ति प्रत्यार्थः अत्र कृतिर्न भवति, अपितु जानाति इत्यत्र ति प्रत्ययस्य वाच्यार्थं कृतिरूपम् अर्थं विहाय आश्रयत्वे लक्षणा क्रियते नैयायिकैः। कारणमिदं वर्तते, अत्र कृतेः बोधः नानुभूतः। यतो हि चैत्रः जानाति इति वाक्यात् ज्ञानाश्रयः चैत्रः एतावन्मात्रं बोधः अनुभवसिद्धः। अतएव अत्र ति प्रत्ययस्य कृतिरूपम् अर्थं विहाय नैयायिकैः ति प्रत्ययस्य कृतौ सक्तस्य आश्रयतायां लक्षणा उच्यते। एवञ्च जानाति इत्यत्र ति प्रत्यार्थः आश्रयता, ज्ञाधात्वर्थः ज्ञानं। पुनः ति प्रत्ययस्य वर्तमानकालः अर्थः। सच कालः कुत्र गच्छेत्? चैत्रः जानाति इति वाक्यस्य यदा अस्माभिः शाब्दबोधः प्रदर्श्यते सर्वदा एवम् उच्यते, ज्ञाधात्वर्थः ज्ञानं। धात्वर्थस्य ज्ञानस्य निरूपितत्वसम्बन्धेन ति प्रत्यार्थे आश्रयतायाम् अन्वयः। ति प्रत्यार्थस्य आश्रयतायाः स्वरूपसम्बन्धेन प्रथमान्तार्थे चैत्रे अन्वयः। पुनः चैत्रपदोत्तरायास्तु विभक्तिः, तदर्थम् एकत्वं चैत्रे गच्छति। एवञ्च शाब्दबोधः ज्ञाननिरूपित आश्रयतावान् एकत्वविशिष्टः चैत्रः इति प्रथमान्तार्थ मुख्य विशेषकः शाब्दबोधः। किन्तु कालः कुत्र गतः, कालस्य अन्वयः कुत्र अस्ति इति विवरणं न क्रियते। यद्यपि नूतनम् अहं वदामि इति न वच्मि, सर्वं न्यायग्रन्थे लिखितं, वस्तुतः तावद् लिखितं
यावत् नैव अस्माभिः पठ्यते न वा पाठ्यते महद् लिखितमस्ति, किन्तु यत् किमपि लिखितं तद् अवश्यम् अस्माभिः व्यवहारे आनेयम्। भवता सर्वत्रैव कुत्रापि पश्यन्तु, टीकाकर्तृभिः सर्वत्रैव ज्ञानाश्रयः चैत्रः, कालः क्व गतः, एकत्वं कुत्र गतं, विवरणमेव न दीयते। अतः अत्रापि आश्रयतायां कालान्वयः नास्ति। कथं नास्ति तदपि वच्मि। अतएव ईदृशे स्थले प्रत्ययार्थे कालान्वयं विहाय धात्वर्थे ज्ञाने एव कालस्य अन्वयः नैयायिकैः अत्रापि विधीयते। एवञ्च अर्थः भवति वर्तमानकालिकं यद् ज्ञानं, वर्तमानकालवृत्ति यद् ज्ञानं, तादृश ज्ञान निरूपिता या आश्रयता, तादृश आश्रयता विशिष्टः एकत्व विशिष्टः चैत्रः। सामान्येन उच्यते चेत् वर्तमानकालिक ज्ञानाश्रयः एकत्व विशिष्टः चैत्रः इति। चैत्रः जानाति इति वाक्यात् बोधः जायते। अतः सर्वत्र वर्तमानकालस्य कृतिरूपे ती प्रत्यार्थेव नैयायिकानां मते अन्वयः नास्ति, अपितु अन्यत्र अन्यत्र अन्यरीत्या तत्र अन्वयः वर्तते। व्युत्पत्तिवाद ग्रन्थः विशिष्य आख्यातार्थ निरूपणं भवद्भिः अवलोक्यते, तदा इमानि सर्वाणि मतानि तत्र द्रष्टुं शक्यन्ते। इदम् एकं वाक्यं नैयायिकानां मते जातम्। एवञ्च नैयायिकाः प्रथमान्तार्थ मुख्य विशेष्यकः शाब्दबोधः इति सामान्येन यद्यपि वदन्ति, किन्तु वयं वैयाकरणाः एवं मन्यामहे नैयायिकानां मते सर्वत्रैव प्रथमान्तार्थ मुख्य विशेष्यकः शाब्दबोधः, किन्तु वस्तुस्थितिरेवं नास्ति। यत्र किञ्चित् प्रथमान्तं पदमेव नास्ति, यथा पचति, अत्र पश्यतु प्रथमान्तार्थ मुख्य विशेष्यकः शाब्दबोधः नास्ति, अपितु पचति इत्यत्र विक्लित्यनुकूल व्यापारानुकूल वर्तमानकालिक कृति मुख्य विशेष्यकः शाब्दबोधः तत्र तत्र प्राप्यते। यत्र नीलो घटः इत्यत्र क्रियापदस्य आवश्यकता नास्ति, क्रियापदम् अनावश्यकं तत्र तत्र, अथवा यत्र प्रथमान्तार्थ मुख्य विशेष्यकः अनुभवसिद्धः गतिर्वर्तते तादृशेषु स्थलेषु प्रायेण प्रथमान्तार्थ मुख्य विशेष्यकः शाब्दबोधः तैः अंगीकृतः, किन्तु अत्र ग्रन्थे प्रथमान्तार्थ मुख्य विशेष्यकः एव बोधः नैयायिकानाम् इति मत्वा अग्रे प्रवर्तते। एवञ्च मन्येऽहं सामान्यतः इदानीं भवतां प्रथमान्तार्थ मुख्य विशेष्यकः शाब्दबोधः कथं भवति, तस्य का प्रक्रिया, सा प्रक्रिया सामान्येन भवता अवगता। यतो हि महान् खलु विषयः शाब्दबोध विषयः। केवलं तत्र वाक्यद्वयं वाक्यत्रयं वाक्यचतुष्टयम् अवगत्य शाब्दबोध प्रक्रिया अस्माभिः अवगता इति वक्तुमेव न शक्यते। अस्तु, इदानीं तर्हि प्रकृतमनुसरामः। पचति व्रजति इति वाक्यं वर्तते। वैयाकरणानां व्यापार मुख्य विशेष्यक शाब्दबोधवादीनां नये एकवाक्यत्वं नास्ति, किन्तु नैयायिकानां मतं यदि अंगीक्रियते तदा एकवाक्यत्वम् आपादितं। कथम् आपादितं पश्यतु। अत्र मन्मते तु नास्ति, पचति व्रजति इत्यत्र अभिप्रायः वर्तते दोषधातुः, तन्मते प्रथमान्तार्थ मुख्य विशेष्यकः शाब्दबोधः भवति। अतः अवश्यम् अत्र प्रथमान्तं पदम् आनेयम्, अध्याहार्यम्। प्रथमान्तं पदम् अध्याह्रियते तदा तु अत्र शाब्दबोधः उपपद्यते। कथं पश्यतु। पचति चैत्रः व्रजति, अत्र चैत्रः इति प्रथमान्तं पदमिदानीम् अध्याहृतम्। न्यायमते किं भवति? पचति चैत्रः व्रजति। पचति इत्यत्र उक्तमेव अस्माभिः विक्लित्तिजनक व्यापारजनक वर्तमानकालिक कृत्याश्रयः एकत्व विशिष्टः चैत्रः। तस्मिन्नेव प्रथमान्तार्थे चैत्र पदार्थे
व्रजति इत्यस्यापि अन्वयः भवति। कथं? संयोगानुकूल व्यापारानुकूल वर्तमानकालिक कृत्याश्रयः। अतः पश्यतु, संयोगानुकूल व्यापारानुकूला या कृतिः सापि कृतिः तम प्रथमान्तार्थं चैत्रं कर्तारं प्रति विशेषणं। पुनश्च विक्लित्तिजनक व्यापारजनिका या कृतिः सा कृतिरपि तस्मिन्नेव कर्तृपदार्थे समवायेन विशेषणम्। एवञ्च एकः अर्थः प्रथमान्तार्थः चैत्रः तादृश एक विशेष्यक बोधजनकत्वात् एकवाक्यत्वं न्यायमते अत्र घटते। मनमते तु एकवाक्यत्वं नास्ति। भवतां मते तस्मिन्नेव प्रथमान्तार्थे उभयोः अन्वयात् तत्र अस्माभिः एकवाक्यत्वम् आपादयितुं शक्यते। एकवाक्यत्वञ्च अत्र नाभिप्रेतम् इति वैयाकरणानाम् अभिप्रायः। एकमिदं मतं, प्रथमान्तं पदम् अध्याहृत्य तादृशः शाब्दबोधः एकवाक्यता प्रयोजकः शाब्दबोधः भवतीति दोषः आपादितः। पुनः नैयायिकमतेन साकम् अनेन ग्रन्थेन आख्यातस्थले प्रत्यार्थ मुख्य विशेष्यक शाब्दबोधस्यापि खण्डनं क्रियते। अर्थात् औत्सर्गिकं स्वाभाविकं यत् प्रत्यार्थस्य प्राधान्यं तदपि यत्र खण्ड्यते। इदानीं पचति इत्यत्र अस्माभिः यस्तावत् प्रत्यार्थः कर्ता तस्य कर्तुः विशेषणत्वं धात्वर्थं प्रति उच्यते, व्यापारस्य प्राधान्यम् उच्यते। अत्र प्रकृत्यर्थस्य प्राधान्यम् उच्यते। औत्सर्गिकः नियमः अस्माभिः त्यज्यते, अपि तु क्रियाप्रधानम् आख्यातं भावप्रधानम् आख्यातम् इति भाष्ये यास्कवचनाभ्यां क्रियायाः प्रकृत्यर्थस्य धात्वर्थस्य प्राधान्यम् अंगीक्रियते इति भवद्भिः सर्वैः ज्ञायते। किन्तु यदि प्रत्यार्थ प्राधान्य सामान्य नियमः अत्र अंगीक्रियते तदापि पचति व्रजति इत्यनयोः एकवाक्यत्वं स्यात्। कुतः स्यात्? पश्यतु, यदि अत्र प्रत्यार्थः प्रधानं तदा ति प्रत्यार्थः कर्ता एव प्रधानं भवति। एवञ्च किं भवति इदानीं? पचति इत्यस्य अर्थः पश्यतु, विक्लित्तिजनक व्यापाराश्रयः एकत्व विशिष्टः कर्ता। पुनः व्रजति इत्यस्यापि कः अर्थः? संयोगानुकूल व्यापाराश्रयः एकत्व विशिष्टः कर्ता। तत्र अयं कर्ता यः वर्तते स एव व्रजनकर्ता। तयोस्तावत् तत्र पुनः अभेदान्वयः। एवञ्च एवं भवति, तत्र विक्लित्त्यनुकूल व्यापाराश्रय कर्तृभिन्नः संयोगानुकूल व्यापारकर्ता। अतः अत्रापि एक विशेष्यक बोधजनकत्वात् एकवाक्यत्वं स्यात्। कदा? यदा प्रत्यार्थस्य कर्तुः कर्मणः वा प्राधान्यम् अस्माभिः अंगीक्रियते। अतः क्रियाप्रधानम् आख्यातं भावप्रधानम् आख्यातम् उभाभ्यां वचनाभ्यां तिगन्तस्थले अस्माभिः प्रत्यार्थ विशेष्यकः शाब्दबोधः प्रत्यार्थ प्राधान्यमपि नाङ्गीक्रियते। किञ्च नैयायिकानां यस्तावत् उद्घोषः प्रथमान्तार्थ मुख्य विशेष्यकः शाब्दबोधः स शाब्दबोधोऽपि अस्माभिः नाङ्गीक्रियते। प्रत्यार्थ प्राधान्यम् अंगीक्रियते तदापि तदेव दूषणं। प्रथमान्तार्थ मुख्य विशेष्यकः शाब्दबोधः अंगीक्रियते तदापि पचति व्रजति इत्यनयोः एकवाक्यत्वं स्यादेव इति वदन्ति। किन्तु मूलं शब्दरत्नग्रन्थः भवद्भिः सर्वैः दृष्टः। किन्तु एवं नास्ति। पचति व्रजति इति वाक्यस्य सर्वदा एकवाक्यत्वं नास्ति इति न। वैयाकरणानामपि अत्र एकवाक्यत्वम् अंगीकृतं। कदा अंगीकृतं तदवगन्तव्यं। भैरवी टीकायां यद्यपि दत्तं, किन्तु या खलु रीतिः भैरवमिश्रेण प्रदर्शिता
सा रीति ही मह्यम न रोचते तत्र किंचित विलक्षणता वर्तते भाव प्रकाशे या रीति प्रदर्शिता सा रीतिरेव वैयाकरण सम्मता भाति कथम भाति पश्यतु ते वदन्ति पचति ब्रजति इत्यत्र च पदम यदा अध्याह्रियते तदा तु एक वाक्यता अस्त्येव चैत्रः पचति ब्रजति च इत्यत्र एक वाक्यत्वं सर्वैरभिमतम् एवञ्च बोधः भवति एक कर्तृका पचिक्रिया गमनक्रिया च अतः चकार पदस्य यदा अध्याहारः तदा वैयाकरणानां मतेपि एक वाक्यत्वम् अस्त्येव तत्र इयान् भेदः वैयाकरणानां मते एक प्रकारकः उभय विशेष्यकः बोधः नैयायिकानां मते चैत्रः एव प्रधानम् एक विशेष्यकः तत्र उभय प्रकारकः द्विप्रकारकः ईदृशः भेदः एतावन् मात्रं भेदः पश्यतु इदानीं किमस्ति एक कर्तृका पाकक्रिया गमनक्रिया अतः द्वयोः क्रिययोः वैयाकरणनये विशेष्यत्वम् एकस्य कर्तुः प्रकारत्वं तन्मते तु एकस्य कर्तुः विशेष्यत्वं क्रियाद्वयस्य प्रकारत्वं किन्तु एकवाक्यत्वं वैयाकरणैरपि अत्र अङ्गीकारजं कथं मम मते दूषणं दीयते तदात्र वैयाकरणा वदन्ति भो एकवाक्यत्वस्य यद् आपादनम् अस्माभिः कृतं तच्च पदम् अन्तरा कृतं च पदं यदा वाक्ये नास्ति तदा अस्य पदद्वयस्य एकवाक्यत्वं नाभिप्रेतं किन्तु भवन्मते अथवा प्रत्यार्थ प्राधान्य स्वीकर्तृमते अत्र एकवाक्यत्वं स्यात् अतः एकवाक्यत्वापादनं च पदं विना च पदं दीयते तदा एकवाक्यत्वं वैयाकरणानामपि अत्र अभिमतं किन्तु भवन्तः सुधियः सर्वे विचारयन्तु भैरीमपि पश्यन्तु या रीति प्रदर्शिता भैरवमिश्रेण सा रीतिः विचारणीया सम्यक् नास्तीति अहं न वदामि तावदस्माकं सामर्थ्यं नास्ति यतोहि वैयाकरणनये तेन शाब्दबोधः प्रदर्शितः एक कर्तृका पचिक्रिया गमनक्रिया च अत्र चार्थः प्रधानतया प्रतीयते किन्तु सर्वत्र वैयाकरणाः वदन्ति च पदं निपात पदं चार्थः निपातार्थः विशेषणतया एव भासते अतः मम भाति यथा भाव प्रकार से उक्तमस्ति एक कर्तृका समुचिता पाकक्रिया गमनक्रिया समुच्चयस्य विशेषणत्वं प्रतिपादितं यथा भाव प्रकाशे सा रीतिः वैयाकरणानुकूला मम भाति भैरवमिश्रेण विषयः यः प्रतिपादितः स समीचीनः भाति किन्तु प्रतिपादन रीतिः तथा सम्यक् मम बुद्धौ न भाति भवन्तः सुधियः स्वयमेव तं ग्रन्थं दृष्ट्वा विचारयन्तु अस्तु इदानीं समयः जातः यद्यपि बहु वक्तव्यस्य इच्छा भवति किन्तु कालस्य प्रतिबन्धः किन्तु इदमहं वदामि अत्र दिनचतुष्टयं यदि भवन्तः सर्वे भवन्ति शाब्दबोधप्रक्रियायाः सामान्यज्ञानं नूनमेव भवति प्रामाणिकञ्च भवति अन्यत् शाब्दबोधप्रक्रियायाः महान् तत्र विषयः वर्तते सर्वे विषयाः वक्तुम् एकत्र न शक्यन्ते तथापि अहं यते प्रयते किञ्चित् वक्तुम् अस्तु धन्यवादः प्रणाम गुरुजी बहुत अच्छा लगा